अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। सूर्यषष्ठी महापर्वणः भक्तिभावान्वितैः सुमधुरैः च गीतैः गुञ्जायमानाः सन्ति देशस्य अनेके घट्टाः। भगवन्तं भास्करं प्रति अर्घ्यसमर्पणात् परं प्रसादग्रहणपुरस्सरं स्यात् व्रतस्य पारणं समापनं च। महाराष्ट्रस्य महासंग्रामे अद्य अवतरेत् प्रधानमन्त्री नरेन्द्र मोदी। धुले नगरे अथ नासिके च संबोधयेत् जनसभे। अमितशाहं समेत्य महायुति महाविकास अघाड़ी इत्येतयोः संयुत्योः दिग्गजाः अपि कुर्युः निर्वाचनपरं प्रचारम्। झारखण्डे हेमंत सोरेनः राहुल गान्धिः च कुर्यातां निर्वाचनपरं प्रचारं। शिवराजः हेमंत बिस्वा शर्मा इत्येषः उत्तरप्रदेशे योगी आदित्यनाथः अखिलेश यादवः कुर्युः सम्बद्धं निर्वाचनपरं प्रचारम्। अलीगढ़ मुस्लिम विश्वविद्यालयस्य अल्पसंख्यकवर्गस्य निर्णयः अद्य संविधानपीठं कुर्यात् वादश्रवणम्। रशिया देशस्य राष्ट्रपतिः व्लादिमीर् पुतिन् इत्येषः ट्रम्प इत्येतस्मै जयाय वर्धापितवान्। उक्तवान् च यूक्रेन संकटस्य उचितसमाधानाय संवादाय आवां सज्जौ। साम्प्रतं वार्ताः विस्तृतीकृताः। सूर्यषष्ठी महापर्वणः भक्तिभावान्वितैः सुमधुरैः च गीतैः देशस्य अनेके घट्टाः गुञ्जायमानाः सन्ति। ध्यातव्यमस्ति यत् सूर्योदये सति एव तस्मै भगवते भास्कराय अर्घ्यसमर्पणात् परं ततः प्रसादग्रहणपुरस्सरं व्रतस्य पारणं समापनमपि अद्य एव जायेत इति। चतुर्दिवसीय सूर्यषष्ठी महापर्वणः तृतीये दिवसे तावत् ह्यः व्रतिनः अस्तङ्गामिने सूर्याय सायङ्कालिकम् अर्घ्यं सश्रद्धं समर्पितवन्तः। नदीजलेषु अवतीर्णाः व्रतिनः तावत् सश्रद्धं सूर्यस्य षष्ठीमातुः च सविधि पूजनं सम्पादितवन्तः। तावत् महाराष्ट्रराज्ये निर्वाचनपरः प्रचारः तीव्रीभूतः अस्ति। नरेन्द्र मोदी अद्य धुले इत्यतः स्वीयनिर्वाचनप्रचाराभियानम् आरभेत। ततः परं प्रधानमन्त्री नासिके विशालजनसभां सम्बोधयेत्। ततः नरेन्द्र मोदी अग्रिमे सप्ताहे महाराष्ट्रे अनवरतं जनसभां करिष्यति इत्यपि अवधेयम्। अवधेयास्पदम् एतदपि यत् महाराष्ट्रस्य 88,200 विधानसभासनेभ्यः नवम्बर मासस्य 20तमे दिनाङ्के एकस्मिन्नेव चरणे मतदानं भविष्यति। परिणामः च नवम्बर मासस्य 23तमे दिनाङ्के उद्घोषयिष्यते। झारखण्डस्य मुख्यमन्त्री हेमंत सोरेनः झारखण्ड मुक्तिमोर्चा इत्येतस्य दलस्य पक्षतः निर्वाचनपरं प्रचारं कुर्यात्। असौ अद्य घाटशिलायां जनसभां सम्बोधयेत्। अपरत्र केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः अपि झारखण्डे भाजपादलाय प्रचाराभियाने संलग्नः भवेत्। शिवराज सिंह चौहानः अद्य पूर्वी सिंहभूम जनपदस्य गौशाला प्राङ्गणे चाकुलिया इत्यत्र जनसभां सम्बोधयेत्। मध्याह्नात् परम् असौ चक्रधरपुरे अपि आयोज्यमानां जनसभां सम्बोधयेत्। तावत् झारखण्डे विधानसभा निर्वाचन प्रचारार्थं कांग्रेस दलस्य नेता लोकसभायां विपक्षनेता च राहुल गान्धी अद्य झारखण्डं प्रति गच्छेत्। असौ तत्र द्वयोः विधानसभा क्षेत्रयोः जनसभे सम्बोधयेत्। राहुल गान्धी सिमडेगा लोहरदगा नगरयोः निर्वाचनसभा माध्यमेन मतदातॄन् स्वपक्षे कर्तुं प्रयतेत। गृहमन्त्री अमित शाहः नवदिल्ल्यां राष्ट्रियान्वेषणाभिकरणेन आयोज्यमानस्य ऐषमः आतङ्कवादनिरोधि सम्मेलनस्य उद्घाटनसत्रे
भागं गृहीतवान्। द्विदिनात्मकं सम्मेलनम् एतत् आतङ्कवादनिरोध्यन्वेषणेषु अभियोजनमभिलक्ष्य परिवर्तमान संवैधानिक संरचनानाम् अथ अनुभवानां सम्बद्धोत्तमप्रथानां च सहभागिताम् आलक्ष्य उदीयमानप्रविधिभिः सह सम्बद्धानि अवसरपथ्याह्वानादीनि आधृत्य विशेषचर्चाभिः समन्वितमस्ति। किं वा द्विदिनात्मकं सम्मेलनम् एतत् अन्ताराष्ट्रियविधिसम्पृक्तसहकार्यादिषु विविधेषु महत्त्वपूर्णेषु विषयेषु केन्द्रितमस्ति। अत्रत्ये कार्यक्रमे गृहमन्त्री तावत् देशस्य आन्तरिकसुरक्षां सीमागतसुरक्षां च निभालयितुं स्वप्राणार्पकेभ्यः वीरभटेभ्यः श्रद्धाञ्जलिमपि समर्पितवान्। कार्यक्रमगतं सत्रं सम्बोधयन् गृहमन्त्री प्रत्यपादयत् यत् 10 वर्षावधये नरेन्द्रमोदिनः प्रधानमन्त्रित्वनिर्वहणक्रमे भारतप्रशासनेन आतङ्कवादविरुद्धं दृढा नीतिः परिपालिता अस्ति इति। प्रधानमन्त्रिणः आतङ्कवादविरुद्धं शून्यसहिष्णुतापरः समुद्घोषः अद्य न केवलं भारतेन प्रत्युत सम्पूर्णेन संसारेण स्वीकृतः अस्ति। नवदिल्ल्यां हि समायोज्यमाने ऐषमः आतङ्कवादनिरोधिसम्मेलने गृहमन्त्री एतदपि उक्तवान् यत् आतङ्कवादरूपसमस्यायाः प्रतीकारे केन्द्रप्रशासनेन महती सफलता अस्ति प्राप्ता। वस्तुतः देशे आतङ्कवादपरासु घटनासु प्रतिशतं 70 न्यूनता अंकिता जाता। जम्मू कश्मीर विधानसभायां गतदिवसे 73तमानुच्छेदस्य पुनःस्थापनप्रस्तावविषये कोलाहलः जातः। भाजपा इत्येतस्य दलस्य विधायकाः पुनःस्थापनात्मकप्रस्तावस्य एतस्य विरोधं कृतवन्तः। ह्यः सदने इंजीनियर रशीद इत्यस्य भ्राता विधायकः च खुर्शीद अहमद शेख इत्यसौ 370तमानुच्छेदस्य पुनःस्थापनापरं पत्रकं प्रदर्शितवान्। तदा सदने कोलाहलमयं वातावरणं जातम्। एतस्मिन् विषये विपक्षनेता सुनील शर्मा आक्षिप्तवान्। ततः सदनस्य कार्याचरणं किञ्चित् कालं यावत् स्थगितमपि अभवत्। जम्मू कश्मीर विधानसभायां 70+300तमानुच्छेदस्य पुनःस्थापनपरं प्रस्तावम् अभिलक्ष्य शहजाद पूनावाला इत्यसौ तीक्ष्णप्रतिक्रियां प्रकटितवान्। कांग्रेसदलम् आक्षेपन् पूनावाला इत्यसौ उक्तवान् यत् यद्दलं भारत जोडो अर्थात् भारतं योजयत इत्युद्घोषं दत्तवत् तद्दलम् अद्य भारत तोडो इत्यस्य अर्थात् भारतं त्रोटयत इत्येतस्य कुत्सितां राजनीतिं कुर्वतः दलस्य समर्थनं करोति। अद्य कांग्रेसदलस्य चरित्रद्वयं जनतासमक्षं तावत् आगतम् इति। झारखंड महाराष्ट्रयोः जायमानं निर्वाचनम् आलक्ष्य निर्वाचनायोगेन बृहत् कार्यजातं विहितमस्ति। आयोगेन एतयोः राज्ययोः अवैधानि 58,500 कोटि रूप्यकाणि निःशुल्कवस्तूनि मद्यादिमादकद्रव्याणि बहुमूल्याभूषणानि च निगृहीतानि सन्ति। निर्वाचनघोषणायाः अनन्तरं महाराष्ट्रे केवलं प्रायः 80,200 कोटि रूप्यकाणि अवैधानि निगृहीतानि। तावत् झारखण्डराज्यात् 58,100 कोटि रूप्यकाणि अवैधानि निगृहीतानि। ज्ञातव्यमस्ति यत् 19,200तमे वर्षे निर्वाचनक्रमे महाराष्ट्रराज्यात् 3,100 कोटितः अपि अधिकरूप्यकाणि अवैधानि निगृहीतानि आसन्। तावत् झारखण्डराज्यात् अपि तदा अवैधानि प्रायः 19 कोटि रूप्यकाणि निगृहीतानि आसन्। संदेशखाली इत्यत्र पीडितानां सहायिकां भाजपादलस्य नेत्रीं रेखापात्राम् इत्येताम् आलक्ष्य पश्चिमबङ्गालराज्ये शासनारूढ तृणमूल कांग्रेसदलस्य नेत्र्याः ममता बनर्जी इत्येतस्याः प्रशासनस्य वरिष्ठः मन्त्री फिरहाद हकीम इत्येषः अभद्रवक्तव्याय आरोपितं गतः। पश्चिमबङ्गाल विधानसभायां विपक्षस्य भाजपादलस्य च नेता शुभेन्दु अधिकारी तस्य अभद्रवक्तव्यं विनिन्द्य आरोपितवान् यत् मन्त्री हकीम इत्यसौ रेखापात्रायै अभद्रशब्दानां प्रयोगं कृतवान्। शुभेन्दु उक्तवान् यत् एतस्मै वक्तव्याय मन्त्रिविरुद्धं कठोरकार्याचरणं भवेत् इति। दिल्ल्याः मेजर ध्यानचंद राष्ट्रीय क्रीडाङ्गणे नवंबर मासस्य 15, 16, 17 दिनाङ्केषु 12 पूर्वोत्तरभारतीयमहोत्सवः आयोजयिष्यते। एतस्मिन् महोत्सवे भारतस्य अष्टलक्ष्मीत्वेन कथ्यमानानां पूर्वोत्तरराज्यानां भोज्यवस्तूनि, वस्त्राणि, कलासङ्गीतादीनि च उपस्थापयिष्यन्ते। सहैव डिसेम्बर मासे नागालैण्डराज्ये आयोक्ष्यमाणाय 25तमाय हार्नबिल महोत्सवाय अपि एतेन विशेषावधानं करिष्यते। संयुक्तराज्य अमेरिकादेशस्य 47तम राष्ट्रपतिरूपेण निर्वाचिताय डोनाल्ड ट्रम्प इत्येतस्मै रशियादेशस्य राष्ट्रपतिः व्लादिमिर पुतिन इत्येषः शुभकामनावचोभिः
वर्धापितवान्। विजयम् एतमालक्ष्य शुभकामनाः प्रकाशयन् पुतिन् इत्यसौ उक्तवान् यत् असौ यूक्रेन सङ्कटप्रकरणे उचितसमाधानार्थं ट्रम्प इत्येतेन सह संवादाय सज्जः अस्ति। निर्वाचनाभियानावधौ तावत् डोनाल्ड ट्रम्प इत्येषः कस्मिंश्चित् संवादक्रमे उक्तवान् आसीत् यत् यदि असौ राष्ट्रपतिः अभविष्यत् तर्हि रशिया यूक्रेन देशयोः मिथः सङ्घर्षस्य आरम्भः एव नैव अभविष्यत्। पुनरपि राष्ट्रपतिपदावाप्तेः 24 होरासु असौ एतस्य सङ्घर्षस्य समाधानं प्रस्तोतुं प्रभवेत् इत्यपि असौ उक्तवान् आसीत्। पुतिन् इत्येषः उक्तवान् यत् तदीयेन अनेन कथनेन अहं प्रभावितः आसम्। असौ च ट्रम्प इत्येतस्मै वीरपुरुषत्वेन ख्यापितवान्। सूर्यषष्ठ्याः अनन्तरं यथायथं प्रत्यागम्यमानं जनसम्मर्दं प्रबन्धयितुं भारतीय रेल विभागेन नवम्बर् मासस्य 8 दिनाङ्कतः 11 दिनाङ्कं यावत् प्रतिदिनं 60,100 विशेष रेलयानानि सञ्चालयिष्यन्ते। तावत् भारतीय रेल विभागेन ऐषमः अक्टोबर् मासस्य 1 दिनाङ्कतः 5 दिनाङ्कं यावत् पर्वकाले अर्थात् विगतेषु 36 दिनेषु प्रायः 4,400 विशेष रेलयानानि सञ्चालितानि। एतैः रेलयानैः 65,00,000 यात्रिणः यात्रां कृतवन्तः। परिवहनक्रमे तावत् एषा उल्लेखनीया उपलब्धिः अस्ति। अवधेयास्पदमस्ति यत् विगतवर्षस्य अपेक्षया ऐषमः प्रतिशतं 73 अधिका रेलसेवा प्रशासनेन समाचरिता। एतस्मिन्नेव क्रमे सूर्यषष्ठी पूजायै गतेषु 4 दिनेषु प्रतिदिनं प्रायः पादोन 200 संख्याकानि रेलयानानि सञ्चालितानि इत्यपि विशेषः। अधुना च पर्वानन्तरं प्रत्यागम्यमानेभ्यः अपि सर्वविध यात्रासौविध्यं कल्पते भारतीयः रेलविभागः। प्रसिद्धलोकगायिकायाः शारदा सिन्हा इत्येतस्याः अन्तिमसंस्कारः ह्यः पटनानगरे पूर्णराजकीयसम्मानेन अनुष्ठितः। शारदा सिन्हा इत्येतस्याः पुत्रः अंशुमान् सिन्हा इत्यसौ मुखाग्निं दत्तवान्। एतस्मिन् अवसरे परिवारजनैः सह तस्याः प्रशंसकाः अपि बहुसङ्ख्यायाम् उपस्थिताः आसन्। सहैव शारदा सिन्हा जयतु सदा अथ सूर्यषष्ठी मातुः अपि जयः इत्युद्घोषः तावत् घट्टे गुञ्जायमानः आसीत्। अवधेयास्पदमस्ति यत् प्रसिद्धा लोकगायिका शारदा सिन्हा इत्यसौ मङ्गलवासरे रात्रिकाले दिवं प्रयाता आसीत्। बिहारस्य स्वरकोकिला इति विरुदेन प्रसिद्धायाः पद्मश्री पद्मभूषणाभ्यां च पुरस्कृतायाः शारदा सिन्हा इत्येतस्याः जनाः अश्रुपूर्णनेत्रैः अन्तिमदर्शनं कृतवन्तः। भारत दक्षिण अफ्रीका दलयोः मिथः क्रिकेट् क्रीडायाः 20-20 स्पर्धापरा शृङ्खला अद्य प्रभृति समारभते। चतुस्पर्धात्मिकायाः शृङ्खलायाः प्रथमस्पर्धा डर्बन् इत्यत्र अद्य क्रीड्येत। ध्यातव्यमेतत् यत् एतस्यां शृङ्खलायां सूर्यकुमार यादवः भारतीयदलस्य नेतृत्वं कुर्यात्। सहैव मुख्यप्रशिक्षकरूपेण तत्र VVS लक्ष्मण इत्यसौ कार्यभारं निभालयेत् इति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।